अथ 25 सर्गः। सबले सागरम् तीर्णे रामे दशरथात्मजे अमात्यौ रावणः श्रीमानब्रवीच्छुकसारणौ समग्रम् सागरम् तीर्णम् दुस्तरम् वानरम् बलम् अभूतपूर्वम् रामेण सागरे सेतुबन्धनम् सागरे सेतुबन्धन्तम् न श्रद्दध्याम् कथञ्चन अवश्यम् चापि सङ्ख्येयम् तन्मया वानरम् बलम् भवन्तौ वानरम् सैन्यम् प्रविश्यानुपलक्षितौ परिमाणम् च वीर्यम् च ये च मुख्याः प्लवङ्गमाः मन्त्रिणो ये च रामस्य सुग्रीवस्य च सम्मताः ये पूर्वमभिवर्तन्ते ये च शूराः प्लवङ्गमाः स च सेतुर्यथा बद्धः सागरे सलिलार्णवे निवेशम् च यथा तेषाम् वानराणाम् महात्मनाम् रामस्य व्यवसायम् च वीर्यम् प्रहरणानि च लक्ष्मणस्य च वीरस्य तत्त्वतो ज्ञातुमर्हतः कश्च सेनापतिस्तेषाम् वानराणाम् महात्मनाम् तच्च ज्ञात्वा यथा तत्त्वम् शीघ्रमागन्तुमर्हतः इति प्रतिसमादिष्टौ राक्षसौ शुकसारणौ हरिरूपधरौ वीरौ प्रविष्टौ वानरम् बलम् ततस्तद्वानरम् सैन्यमचिन्त्यम् लोमहर्षणम् सङ्ख्यातुम् नाध्यगच्छेताम् तदा तौ शुकसारणौ तत्स्थितम् पर्वताग्रेषु निर्झरेषु गुहासु च समुद्रस्य च तीरेषु वनेषूपवनेषु च तरमाणम् च तीर्णम् च तर्तुकामम् च सर्वशः निविष्टम् निविशच्चैव भीमनादम् महाबलम् तद्बलार्णवमक्षोभ्यम् ददर्शा ते निशाचरौ तौ ददर्श महातेजाः प्रतिच्छन्नौ विभीषणः आचचक्षे स रामाय गृहीत्वा शुकसारणौ तस्यैतौ राक्षसेन्द्रस्य मन्त्रिणौ शुकसारणौ लङ्कायाः समनुप्राप्तौ चारौ परपुरञ्जया तौ दृष्ट्वा व्यथितौ रामम् निराशौ जीविते तथा कृताञ्जलिपुटौ भीतौ वचनम् चेदमूचतुः आवामिहागतौ सौम्य रावणप्रहिताबुभौ परिज्ञातुम् बलम् सर्वम् तदिदम् रघुनन्दन तयोस्तद्वचनम् श्रुत्वा रामो दशरथात्मजः अब्रवीत् प्रहसन् वाक्यम् सर्वभूतहिते रतः यदि दृष्टम् बलम् सर्वम् वयम् वासु समाहिताः यथोक्तम् वा कृतम् कार्यम् छन्दतः प्रतिगम्यताम् अथ किञ्चिददृष्टम् वा भूयस्तद्द्रष्टुमर्हतः विभीषणो वा कार्त्स्न्येन पुनः सन्दर्शयिष्यति न चेदम् ग्रहणम् प्राप्य भेतव्यम् जीवितम् प्रति न्यस्तशस्त्रौ गृहीतौ च न दूतौ वधमर्हतः प्रच्छन्नौ च विमुञ्चेमौ चारौ रात्रिम् चरावुभौ शत्रुपक्षस्य सततम् विभीषणविकर्षिणौ प्रविश्य महतीम् लङ्काम् भवद्भ्याम् धनदानुजः वक्तव्यो रक्षसाम् राजा यथोक्तम् वचनम् मम यद्बलम् त्वम् समाश्रित्य सीताम् मे हृतवानसि तद्दर्शय यथा कामम् ससैन्यश्च सबान्धवः श्वः काल्ये नगरीम् लङ्काम् सप्राकाराम् सतोरणाम् रक्षसाम् च बलम् पश्य शरैर्विध्वंसितम् मया क्रोधम् भीममहम् मोक्ष्ये ससैन्ये त्वयि रावण श्वः काल्ये वज्रवान् वज्रम् दानवेष्विव वासवः इति प्रतिसमादिष्टौ राक्षसौ शुकसारणौ जयेति प्रतिनन्द्यैनम् राघवम् धर्मवत्सलम् आगम्य नगरीम् लङ्कामब्रूताम् राक्षसाधिपम् विभीषणगृहीतौ तु वधार्थम् राक्षसेश्वर दृष्ट्वा धर्मात्मना मुक्तौ रामेणामिततेजसा एकस्थानगता यत्र 4 पुरुषर्षभाः लोकपालसमाः शूराः कृतास्त्रा दृढविक्रमाः रामो दाशरथिः श्रीमान् लक्ष्मणश्च विभीषणः सुग्रीवश्च महातेजा महेन्द्रसमविक्रमः एते शक्ताः पुरीम् लङ्काम् सप्राकाराम् सतोरणाम् उत्पाट्य सङ्क्रामयुतम् सर्वे तिष्ठन्तु वानराः
यादृशम् तद्धि रामस्य रूपम् प्रहरणानि च वधिष्यति पुरीम् लङ्कामेकस्तिष्ठन्तु ते त्रयः रामलक्ष्मणगुप्ता सा सुग्रीवेण च वाहिनी बभूव दुर्धर्षतरा सर्वैरपि सुरासुरैः प्रहृष्टयोधाध्वजिनी महात्मनाम् वनौकसाम् सम्प्रति योद्धुमिच्छताम् अलम् विरोधेन शमो विधीयताम् प्रदीयताम् दाशरथाय मैथिली इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 25 सर्गः।